स्वागतम् अत्र भवताम्। पूर्वं भवद्भिः ज्ञातं यत् उपमा एव सर्वप्रथमं लक्षणीया भवति। यतो हि उपमा ज्ञानात् समेषाम् अलङ्काराणां ज्ञानं तथैव सम्भवति यथा ब्रह्मज्ञानात् सकलस्य विश्वस्य जगतः ज्ञानं भवति। इदानीम् अप्पै दीक्षितः उपमां लक्षयितुं प्रारभते। तत्र पूर्वं सः केषाञ्चन प्राचीनानाम् आचार्याणां लक्षणानि उद्धरति समालोचयति च। तत्र प्रथमं लक्षणं वर्तते कस्यचन प्राचीनाचार्यस्य। स प्राचीन आचार्यः उपमा विषये वदति। उपमानोपमेयत्व योग्ययोरर्थयोर्द्वयोः हृद्यं साधर्म्यमुपमा इत्युच्यते काव्यवेदिभिः। ये काव्यं विदन्ति जानन्ति ते काव्यवेदिनः सन्ति आलङ्कारिकाः। तैः आलङ्कारिकैः इति उच्यते। एवं कथ्यते। किं कथ्यते? यत् उपमा अस्ति, उपमालङ्कारः भवति। अत्र उपमा वर्तते लक्ष्यभूता। साधर्म्यम् अस्ति लक्षणम्। उपमा लक्ष्या, साधर्म्यं लक्षणम्। तर्हि वाक्यं भवति उपमानोपमेयत्वयोग्ययोः द्वयोः अर्थयोः हृद्यं साधर्म्यम् उपमा उच्यते। ययोः द्वयोः अर्थयोः उपमानत्वस्य योग्यता भवति एवं उपमेयत्वस्य योग्यता भवति। तयोः द्वयोः अर्थयोः आह्लादकं हृद्यं हृदयस्य प्रियं यत् साधर्म्यं सादृश्यं तदेव उपमा शब्देन कथ्यते। उपमालङ्कारः कथ्यते। उपमानत्वस्य उपमेयत्वस्य च योग्ययोः द्वयोः अर्थयोः साधर्म्यम् उपमा। तत्र उपमानोपमेयत्व योग्ययोः इति पदस्य विग्रहः एवं भवति। उपमानं च उपमेयं च उपमानोपमेये। तयोः उपमानोपमेययोः भावः उपमानोपमेयत्वम्। तस्य उपमानोपमेयत्वस्य योग्यौ उपमानोपमेयत्व योग्यौ तयोः त्वप्रत्ययः एवं योग्य शब्दः द्वन्द्व समासान्ते श्रुतः वर्तते। अतः त्वयोग्य इति पदयोः उपमान शब्देन उपमेय शब्देन चापि संबंधः भवति। भवद्भिः ज्ञायते एव यत् द्वन्द्वादौ
द्वंद्व मध्ये द्वंद्वान्ते च श्रूयमाणं पदं प्रत्येकम् अभिसंबध्यते। अस्मिन् नियमे पदपदं शब्दस्य बोधकं वर्तते, न तु सुप्तिङन्तम् एव पदम् इति। अतः त्वप्रत्ययः वर्तते, अतः तस्यापि योगः भवति। एवं योग्यः योग्य इति पदं भवति, तस्यापि प्रत्येकं योगः भवति। महाभाष्ये तथा प्रतिपादितं वर्तते, यदत्र पदपदेन शब्दः ग्राह्यः स शब्दः प्रत्ययरूपोऽपि भवति। अस्तु, एतत्तु व्याकरणविषयः स त्यज्यते। तर्हि उपमानत्वस्य योग्यः यः अर्थः एवं उपमेयत्वस्य योग्यः यः अर्थः, तयोः द्वयोः अर्थयोः हृद्यं रमणीयं सादृश्यम् उपमा उच्यते। अत्र द्वयोः अर्थयोः इति कथनेन अनन्वयालंकारे अतिव्याप्तिः न भवति। अनन्वयालंकारे हि एकस्यैव पदार्थस्य साधर्म्यं वर्ण्यते, मुखम इव मुखम अथवा चंद्र इव चंद्रः। तत्र काल्पनिकं सादृश्यं वर्ण्यते, तत्र उपमायाः लक्षणं न गच्छेत्। अतः द्वयोः अर्थयोः, द्वयोः इति पदं दत्तं, द्वयोः अर्थयोः इति उक्तम्। साधर्म्यं हि भिन्नयोः एव पदार्थयोः भवति। तत् साधर्म्यं सादृश्यं वा समान धर्मः भवति। समान धर्मः एव सादृश्यम् उच्यते न्यायमते। स धर्मः क्वचित् गुणरूपः भवति, क्वचित् क्रियारूपः भवति। समान धर्मः साधर्म्यम्, यथा मुखचंद्रयोः आह्लादकत्वं यः वर्तते समान धर्मः, स एव सादृश्यम् अस्ति। किंतु मीमांसा वैयाकरणादि मते सादृश्यम् अतिरिक्तः पदार्थः वर्तते, सप्तभ्यः पदार्थेभ्यः भिन्नः स पदार्थः भवति। अतः सादृश्यं यत् भवति, साधर्म्यं यत् भवति, तत् साधारण धर्मेण प्रयोज्यं भवति। साधारण धर्मः साधर्म्यस्य प्रयोजकः भवति, न तु साधारण धर्मः एव सादृश्यम्। एवं यद् भवतु, समान धर्म रूपं भवतु सादृश्यम्, अथवा समान धर्म प्रयोज्यं पदार्थान्तरं सादृश्यं भवतु, यद् भवतु, किन्तु धर्म्यं सादृश्यं यदस्ति तदेव उपमा उच्यते। एवं प्राचीनाचार्यस्य इदम् उपमा लक्षणम् अस्ति। अस्य व्याख्यानम् अप्पै दीक्षितेन स्वयं विधीयते। तत्र उच्यते, पदार्थयोः द्वयो अर्थयोः इति विशेष्य दलं वर्तते, तस्य विशेषणं दत्तं वर्तते उपमानोपमेयत्व योग्ययोः। तो इति विशेषणं किमर्थं वर्तते इति विशेषण पद प्रयोगस्य प्रयोजनं किम् अस्ति, एतावदेव
उपमा लक्षणं भवतु द्वयोः अर्थयोः हृद्यं साधर्म्यम् उपमा। तर्हि एतत् पदं किमर्थं? तदा अप्पय दीक्षितः कथयति यत् कस्मिन् पदार्थे उपमेयत्व योग्यता भवति, कस्मिंश्च पदार्थे उपमानत्वस्य योग्यता भवति, कः पदार्थः उपमानं भवितुम् अर्हति, कः पदार्थः उपमेयः भवितुम् अर्हति इत्यत्र कवीनां प्रसिद्धिः एव प्रमाणं वर्तते। एवं उपमानं प्रसिद्धः पदार्थः भवति, उपमेयः भवति, अप्रसिद्धः पदार्थः। प्रसिद्धेन अप्रसिद्धस्य तुलना क्रियते इति स्पष्टं वर्तते। अग्रे अप्पय दीक्षितेन लिख्यते कवि प्रसिद्ध्यनुरोधेन, कविः या वर्तते प्रसिद्धिः तस्याः अनुरोधेन उपमानोपमेयत्व योग्ययोः एव अर्थयोः साधर्म्यम् उपमा, न तु अतथाभूतयोः अर्थात ययोः पदार्थयोः उपमानत्वस्य योग्यता उपमेयत्वस्य योग्यता वा प्रसिद्धा नास्ति। कवि संप्रदाये ययोः पदार्थयोः उपमानत्वम् उपमेयत्वं वा प्रसिद्धं नास्ति, तयोः पदार्थयोः साधर्म्यम् उपमालंकारः न मन्यते। अतः उपमा यत्र नास्ति तस्मिन् सादृश्ये न गच्छेत् उपमायाः लक्षणम्, एतदर्थम् उपमानोपमेयत्व योग्ययोः इति उक्तम्। अतएव यदि केनचित् उच्यते कुमुदम् इव मुखं प्रसन्नम्, तो अत्र उपमा न मन्यते इत्यादि न उपमा। कुमुदम् उपमानत्वेन प्रयुक्तम्, मुखम् उपमेयत्वेन प्रयुक्तम्, प्रसादः यः वर्तते स साधारण धर्मः इव शब्दः उपमावाचकः। तो अत्र कुमुदस्य सादृश्यं मुखे वर्णितम्, किन्तु कुमुदे मुखस्य यत् उपमानत्वं वर्तते तत् कवि प्रसिद्धो नास्ति। केनचिदपि कविना मुखस्य उपमा कुमुदेन न दत्ता। तो यदि कश्चित् कुमुदस्य सादृश्यं मुखे वर्णयति, कुमुदं कुमुदनामकं पुष्पं मुखस्य उपमानं करोति, तर्हि कुमुदे मुखस्य उपमानत्वस्य प्रसिद्धेः अभावेन कुमुद सादृश्यं वर्ण्यमानम् उपमालंकारः इति वक्तुं न शक्यते। तो कुमुदे मुखस्य उपमान योग्यता नास्ति। अत्र लक्षणं न गच्छेत्, एतदर्थमेव प्राचीनाचार्येण स्वलक्षणे उपमानोपमेयत्व योग्ययोः इति प्रत्तम् विशेषणम्। पुनः अग्रे साधर्म्यम् इति यत् विशेष्य पदं वर्तते तस्य विशेषणम् अस्ति हृद्यम्। हृदय शब्दस्य अर्थः हृदयस्य प्रियम्, हृद्यम् उच्यते अर्थात रमणीयम् सुंदरम् इति अर्थः। तो साधर्म्यम् इत्यस्य यदि
हृद्यम इति विशेषणं न दीयते तर्हि कः दोषः? तर्हि कथयति यत् हृद्यम सादृश्यम यत्र न भवति तत्र उपमा न स्वीक्रियते। अतः अहृद्यम यत् साधर्म्यम अथवा अहृद्यः साधारण धर्मः यदि साधर्म्य प्रयोजकः तर्हि तत्र उपमा न भवति। तत्र उपमायाः लक्षणस्य या अतिव्याप्ति भवति ताम निरुद्धुम हृद्यम इति विशेषणं दत्तम्। अग्रे लिख्यते तथा भूतयोः अपि, तथा भूतयोः अपि अर्थात उपमानोपमेयत्व योग्ययोः अपि द्वयोः पदार्थयोः यदि अहृद्यम साधर्म्यम भवति तर्हि अहृद्यम साधर्म्यम न तथा अर्थात तथा उपमा न मन्यते। कीदृशं साधर्म्यम? तो वस्तुत्व द्रव्यत्वादि कृतम यथा उच्यते गो सदृशो गवयः। तो गो अपि गौ ह्यपि द्रव्यम वर्तते, गवयोपि यह पशु विशेषः सोपि द्रव्यम वर्तते। वस्तु तो सकलम भवति, अतः वस्तुत्वेन समेषां पदार्थानां सादृश्यं भवति। अतः वस्तुत्व धर्मेण एवं द्रव्यत्व धर्मेण यत् साधर्म्यं वर्ण्यते, वस्तुत्व द्रव्यत्वादि साधारण धर्म प्रयोज्यम यत् भवति साधर्म्यम तत् हृद्यम न भवति, आह्लादकम न भवति। यतः तत्र उपमा न स्वीक्रियते। तदेव उक्तम तथा भूतयोः अपि वस्तु द्रव्यत्वादि कृतम अहृद्यम साधर्म्यम न तथा उपमा न, किंतु हृद्यम एव कांतिमत्वादिकम सादृश्यम अथवा साधारण धर्म यह वर्तते तत्कृतम साधर्म्यम उपमा भवति तत्प्रयोज्यम भवति। यथा मुखे चंद्रे च कांति भवति, तो कांति रूपः यः धर्मः तत्प्रयोज्यम यत् सादृश्यं भवति तत्र सादृश्ये हृद्यता भवति, चमत्कारः भवति। एवं अग्रे उच्यते अन्येपि ये अलंकाराः भवन्ति ते तदैव काव्यशोभाकराः भवन्ति यथा यदा ते हृद्याः भवन्ति। यथा हृद्यम एव साधर्म्यम उपमा अलंकारः उच्यते तथैव अन्ये अपि अलंकाराः यदि हृद्याः भवन्ति तदैव काव्यशोभाकराः भवन्ति, काव्यस्य शोभायाः जनकाः भवन्ति। काव्यशोभाकरान् धर्मान् अलंकारान् प्रचक्षते इति पूर्वं दण्डिना उक्तं, तो मन्ये दण्डिमतम् आश्रित्य इदं कथनं वर्तते अप्पय दीक्षितस्य। यतो हि अन्ये वामनादयः गुणजन्य शोभायाः अतिशयस्य हेतून अलंकारान् मन्यन्ते। वामनादि मते अलंकाराः गुणजन्य शोभायाः अतिशयस्य हेतवः न तो शोभाकराः सन्ति, शब्दार्थ रूप काव्यस्य शोभायाः जनकाः सन्ति। अस्तु एतत् अन्यत्। अत्र उच्यते कवि समय प्रसिद्ध्यनुरोधेनैव हृद्यता यदा भवति साधर्मे एवं अन्येषु अलंकारेषु च तदैव उपमा अलंकारः मन्यते एवं अन्ये अलंकाराः। अतएव केचन अलंकाराः अपैदीक्षितैः प्रस्तूयन्ते यत्र अलंकारत्वं नास्ति अलंकारत्वस्य
भ्रमः वर्तते। उदाहरणानि दीयन्ते अलङ्कारास्तु न सन्ति ते, यथा गोसदृशः गवयः इति न उपमा। गवि गवये च द्रव्यत्वेन एवं च वस्तुत्वेन यत् सादृश्यं तत् न चमत्कारी। एवं गौर्बाहिकः, अत्र गौः एवं बाहिक पदार्थः यः वर्तते, तो यद्यपि अत्र बाहिके गोत्वम् आरोपितम् अतः रूपकं वक्तुं शक्यते, किन्तु अत्र रूपकस्य मूलं यत् सादृश्यं वर्तते तत् सादृश्यं हृद्यं नास्ति। एवं संदेहालंकारः यद् भवति स्थाणुर्वा पुरुषो वा, तो अत्र संदेहः वर्तते, अलंकारः स संदेहः नास्ति। यतोहि अत्र चमत्कारी धर्मेण सादृश्यं नास्ति, एवं संदेहोऽपि वर्तते सादृश्य मूलकः, किंतु अत्र कश्चन चमत्कारः न भवति। तो अत्र हृद्यः संदेहः नास्ति। एवं इदं रजतं, सुक्तौ रजतस्य या प्रतीतिः सा भ्रांतिः उच्यते, किंतु सा भ्रांतिः भ्रांतिमान अलंकारः नास्ति। एवं नायं सर्पः इति न अपह अपहनुतिः। अपहनुतौ प्रकृतस्य प्रतिषेधः भवति, अप्रकृतस्य स्थापनं भवति। तर्हि अत्र प्रकृतस्य सर्पस्य निषेधः कृतः, न अयं सर्पः अपितु अन्यः पदार्थः रज्जुआदि रूपः। तो अत्रापि अपहनुतिः अलंकारः नास्ति, केवलं पहनौ मात्रं वर्तते। एवं विवक्षितं यत्र प्रकारान्तरेण उच्यते तत्र पर्यायोक्तं भवति। यथा पीनो देवदत्तो दिवा न भुङ्क्ते, केनचित् पृष्टं यत् देवदत्तः कदा भुङ्क्ते, तदा साक्षात् तेन न उक्तं यत् अयं रात्रौ भुङ्क्ते, किंतु उक्तं पीनो देवदत्तो दिवा न भुङ्क्ते। तो दिने भोजनाभावः वर्तते, तो दिनाधिकरणक भोजनाभाव विशिष्टम देवदत्ते यत् पीनत्वं वर्तते तत् रात्रि भोजनं विना संगतं न भवति। अतः अत्र रात्रि भोजनम इति अर्थः प्रकारांतरेण उक्तः। पीने देवदत्ते दिवा भोजनाभाव रूपेण प्रकारांतरेण उक्तः रात्रि भोजन रूपः अर्थः। तो पर्यायोक्तं तु अत्र वर्तते, पर्यायेण उक्तम् अस्ति, किंतु पर्यायोक्तः अलंकारः नास्ति। एवमेव पर्वतो बह्निमान् इति वाक्यश्रवणानन्तरं पर्वते बह्निः अनुमीयते, किंतु अत्र अनुमानालंकारः न स्वीक्रियते। एवमेव स देवदत्तः इत्यत्र केनचित् देवदत्तः स्मर्यते, तर्हि एतत् स्मरणमपि अलंकारः नास्ति। पूर्वं प्रतिपादितं यत् सादृश्य ज्ञानेन उद्बुद्धः संस्कारः ज भवति, चमत् भवति, और स्मृति चमत्कारिणी यदि भवति तदेव अलंकारः स्मरणालंकारः। एवमेव यथा संख्यम अत्र अलंकारः नास्ति। यथा तस्थस्थमिपां तान् तं त अम, इदं सूत्रं वर्तते व्याकरणस्य।
तस् इत्यस्य स्थाने ताम आदेशः भवति, खस इत्यस्य स्थाने थ आदेशः भवति, एवं थ इत्यस्य स्थाने त आदेशः भवति, मिप इत्यस्य स्थाने अम आदेशः भवति। क्रमेण आदेशः भवति तस् तस् थ मिप, एवं अत्रापि क्रमेण वर्णितं वर्तते। तो यथा संख्यालंकारः यत्र नास्ति यथा संख्यम वर्तते। एवं पुत्रेण सहागतः पिता इति सहोक्तिः अस्ति, किन्तु अलंकारः नास्ति। तेन बिना गतः इत्यत्र बिना पदार्थस्य उक्तिः अस्ति, किन्तु अत्र विनोक्ति अलंकारः न स्वीक्रियते। एवं केनचित् उक्तं कि कः कः धावति, सद धावन पदार्थः कीदृशः वर्तते इति केनचित् पृष्टं, तर्हि उत्तरं दीयते श्वेतो धावति। तो अत्र श्लेषः अस्ति, किन्तु अलंकारः नास्ति। उत्तरं वर्तते श्वा इतः धावति, कः धावति इत्यस्य उत्तरं वर्तते श्वा कुक्कुरः इतः धावति। एवं च स कुक्कुरः कीदृशः वर्तते, तो श्वेतः वर्तते। तो श्वेत शब्देन अत्र अर्थद्वयं प्रतीयते, किन्तु श्लेषः अत्र नास्ति, अलंकारः। एवं अप्पय दीक्षितेन उच्यते यत् कवि प्रसिद्धिः एव तत्र प्रमाणं वर्तते, यत् कुत्र हृद्यता भवति, कीदृशे रूपके हृद्यता भवति, एवं सहृदयानाम् अनुभवः अपि तत्र प्रमाणताम् एति। ईदृशः वर्तते अलंकारः उपमालंकारः। तो उपमालंकारस्य लक्षणं प्राचीनेन एवं प्रतिपादितम्, उपमानोपमेयत्व योग्ययोः द्वयोः अर्थयोः हृद्यं साधर्म्यम् उपमा वर्तते। उपमानोपमेयत्व योग्ययोः इति यद् विशेषणं दत्तं तस्य प्रयोजनम् अत्र प्रतिपादितम्। एवं हृद्यम् इति विशेषणं यद् दत्तं साधर्म्यस्य, तस्यापि विस्तरेण प्रयोजनं प्रतिपादितं कि हृद्यमेव साधर्म्यम् उपमा यथा भवति, तथा हृद्य एव आरोपः रूपकं भवति, हृद्य एव संदेहः संदेहालंकारः भवति, हृद्या एव भ्रांति भ्रांतिमानलंकारः भवति, हृद्या एव अपहनुतिः अपहनुतिः अलंकारः भवति, एवं हृद्यम् एव पर्यायोक्तं पर्यायोक्तालंकारः भवन्ति। एवं यावन्तः अत्र अलंकारा भाषा प्रवर्तिता, तत्र सर्वत्र योज्यं यत् हृद्यता भवेत्, हृद्यम् एव यथासंख्यं भवति, हृद्या एव शयोक्ति भवति इत्यादि। एवं अपय दीक्षितेन कस्यचन प्राचीनाचार्यस्य लक्षणं प्रतिपादितम्। अपय दीक्षित ने यहाँ किसी प्राचीन आचार्य की उपमा का लक्षण बताया, क्योंकि पहले उन्होंने बताया था कि उपमा का लक्षण पहले बताना चाहिए। उपमा का ज्ञान जब हो जाएगा तो सहृदयों को, माने जिज्ञासुओं को, सारे अलंकारों को ज्ञान हो जाएगा, जैसे ब्रह्म के ज्ञान से सारे पदार्थों का ज्ञान हो जाता है। तो यहाँ इन्होंने बताया कि किसी प्राचीन आचार्य का कथन है कि उन्हीं दो अर्थों में रमणीय जो सादृश्य है उसे उपमा कहते हैं, जिन दोनों अर्थों में उपमानत्व और उपमेयत्व की योग्यता हो। और उपमानोपमेयत्व योग्यता कहने का मतलब है कि कवि लोग या कवियों के संप्रदाय में जहां पर जिस पदार्थ की उपमानता मानी जाती है, उपमेयता मानी जाती है, उसी का सादृश्य जो है उपमा
अलंकार माना माना जाएगा। अब कुमुद का सादृश्य मुख में वर्णित होगा कि कुमुद के जैसा मुख है, तो ये सादृश्य उपमा अलंकार नहीं है। उसी प्रकार साधर्म में जो है सादृश्य, उसको हृदय होना चाहिए, चमत्कारी होना चाहिए। जैसे गो जैसा गवय होता है, तो यहाँ गो और गवय, नीलगाय जिसको कहते हैं, तो गो और गवय में सादृश्य है वस्तुत्व धर्म के चलते, हृदय द्रव्य दोनों है तो द्रव्यत्व के चलते, लेकिन इससे द्रव्यत्व वस्तुत्व से प्रयोज्य जो सादृश्य है वो चमत्कारी नहीं है, अतः ये उपमा अलंकार नहीं होगा। और इसी प्रसंग में इन्होंने अनेक अलंकारों के विषय में बताया कि ये सब केवल संदेह हो जाना ही संदेह अलंकार नहीं है, केवल भ्रांति हो जाना ही भ्रांति अलंकार नहीं है। एवं अप्पय दीक्षितेन अत्र प्राचीनस्य कस्यचन आचार्यस्य उपमा लक्षणं प्रस्तुतं, तस्य लक्षणस्य अभिप्रायः अपि अप्पय दीक्षितेन प्रकाशितः। पुनः अग्रे अस्य लक्षणस्य खंडनम अप्पय दीक्षितेन करिष्यते इति।